नवदुर्गास्तते शैलपुत्री वन्दे वाञ्छितलाभाय चन्द्रार्द्धकृतशेकराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं ब्रह्मचारिणी धनाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा चन्द्रघण्टा पिण्डजप्रवरारूढा चण्डकोपास्त्रकैर्युता प्रसादम् तनुता मह्यम् चन्द्रघण्टेति विसृता कूष्माण्डा सुरा सम्पूर्णकलसम् रुधिराप्लुतमेव च धाना कूष्माण्डा मे स्कन्दमाता सिंहासनगता नित्यं पद्माञ्चितकरद्वया सुभदास्तु सदा देवी स्कन्दमाता यात्यायनी चन्द्रहासोज्ज्वलकरा शार्धूलवरवाहना कात्यायिनी शुभं दद्यात् देवेदा घातिनी। कालरात्रिः एकवेणी जपाकर्णा पूरा नग्नाकरा स्थिता लम्भोऽष्टीकर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताङ्कण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी महागौरी श्वेते वृषे समारूढा श्वेताम्भरधरा सुचिः महागौरी शुभं दद्यात् महादेवा प्रमोददा सिद्धरात्रिः सिद्धगन्धर्वयक्षा ध्यैरसुरैरं सेव्यमाना सेव्यमारा सदा पायात् सिद्धिदा सिद्धिदायिनी ॐ शान्ति शान्ति शान्तिः नवदुर्गास्तते शैलपुत्री वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेकराम् वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं ब्रह्मचारिणी धनाकरपद्माभ्याम् अक्षमालाकमण्डलो देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा चन्द्रघण्टा